ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। श्रीमन्नारायणीयं दशकं 24 श्लोका 10। अरे क्व असौ अरे क्वासौ सकल जगत आत्मा हरिः इति। सकल जगत आत्मा हरिः इति। सकल जगदात्मा हरिरिति। सकल जगदात्मा हरिरिति। अरे क्वासौ सकल जगदात्मा हरिरिति। अरे क्वासौ सकल जगदात्मा हरिरिति। प्रभिन्ते स्म स्तम्भं प्रभिन्ते स्म स्तम्भं चलितकरवालः दितिसुतः प्रभिन्ते स्म स्तम्भं चलितकरवालो दितिसुतः। प्रभिन्ते स्म स्तम्भं चलितकरवालो दितिसुतः। अरे क्वासौ सकल जगदात्मा हरिरिति। प्रभिन्ते स्म स्तम्भं चलितकरवालो दितिसुतः। अरे क्वासौ सकल जगदात्मा हरिरिति। प्रभिन्ते स्म स्तम्भं चलितकरवालो दितिसुतः। अतः पश्चात् विष्णो अतः पश्चात् विष्णो न हि वदितुम् ईशः अस्मि सहसा न हि वदितुमीशोऽस्मि सहसा अतः पश्चाद् विष्णो न हि वदितुमीशोऽस्मि सहसा। अतः पश्चाद् विष्णो न हि वदितुमीशोऽस्मि सहसा। कृपात्मन् विश्वात्मन् पवनपुरवासिन् मृडय माम्। कृपात्मन् विश्वात्मन् पवनपुरवासिन् मृडय माम्। कृपात्मन् विश्वात्मन् पवनपुरवासिन् मृडय माम्। अतः पश्चात् विष्णो न हि वदितुमीशोऽस्मि सहसा। कृपात्मन् विश्वात्मन् पवनपुरवासिन् मृडय माम्। अतः पश्चात् विष्णो न हि वदितुमीशोऽस्मि सहसा। कृपात्मन् विश्वात्मन् पवनपुरवासिन् मृडय माम्। अरे क्वासौ सकल जगदात्मा हरिरिति। प्रभिन्ते स्म स्तम्भं चलितकरवालो दितिसुतः। अतः पश्चाद् विष्णो न हि वदितुमीशोऽस्मि सहसा। कृपात्मन् विश्वात्मन् पवनपुरवासिन् मृडय माम्। अरे क्वासौ सकल जगदात्मा हरिरिति। प्रभिन्ते स्म स्तम्भं चलितकरवालो दितिसुतः। अतः पश्चात् विष्णो न हि वदितुमीशोऽस्मि सहसा। कृपात्मन् विश्वात्मन् पवनपुरवासिन् मृडय माम्। अरे क्वासौ सकल जगदात्मा हरिरिति। प्रभिन्ते स्म स्तम्भं चलितकरवालो दितिसुतः। अतः पश्चाद् विष्णो न हि वदितुमीशोऽस्मि सहसा। कृपात्मन् विश्वात्मन् पवनपुरवासिन् मृडय माम्। अरे क्वासौ सकल जगदात्मा हरिरिति। प्रभिन्ते स्म स्तम्भं चलितकरवालो दितिसुतः। अतः पश्चाद् विष्णो न हि वदितुमीशोऽस्मि सहसा। कृपात्मन् विश्वात्मन् पवनपुरवासिन् मृडय माम्।